राजश्री सोल से सारी अपडेट्स पाने के लिए बेल आइकन दबाइए। अथ दुर्गा सूक्तम् ॐ जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानावेव सिन्धुम् दुरितात्यग्निः तामग्निवर्णान् तपसा ज्वलन्तीम् वैरोचनीम् कर्म फलेषु जुष्टा दुर्गान् देवीगुम् शरणमहम् प्रपद्ये सुतरसि तरसे नमः अग्ने त्वम् पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुला न उर्वी भवातो कायतनयाय शय्योः विश्वानि नो दुर्गः जातवेदः सिन्धुम् न नावा दुरितातिपर्षे अग्ने अत्रिवन्मनसा गृणानोऽस्माकम् बोध्य वितातनूनाम् पृतनाजितगुम् सह मानमुग्रमग्निगुम् हुलेम परमात्सधस्तात् स नः पर्षदति दुर्गाणि विश्वाक्षाम देवो अतिदुरितात्यग्निः रत्नोषि कमेद्यो अध्वरेषु सनाच्च होतानव्यश्च सत्सि स्वाम् चाग्ने तनुवम् पिप्रयस्वास्मभ्यम् च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तम् तवेन्द्रविष्णोरनु सञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवेल्लोक इह मादयन्ताम् कात्यायनाय विद्महे कन्यकुमारि धीमहि तन्नो दुर्गः प्रचोदयात्।